श्रीमत्पयोनिधिनिकेतनचक्रपाणी भोगीन्द्रभोगमनिराजितपुण्यमूर्ति योगी स शाश्वतशरण्यभवाब्धि पोता लक्ष्मीनृसिंह मम देहि करावलम्बं ब्रह्मेन्द्र सङ्घट्टिताङ्घ्रिकमलामलकान्ति कान्ता लक्ष्मीलसत्कुचसरोरुहराजहंसा लक्ष्मीनृसिंह मम देहि करावलम्बं संसारदावदहनाकरभीकरोरु ज्वालावलिभिरतिदग्धतनुरहस्य त्वत्पादपद्मसरसीशरणागतस्य लक्ष्मीनृसिंहमम देहि करावलम्बं संसारजालपतितस्य जगन्निवासा सर्वेन्द्रियार्दबडिसाग्रझशोपमस्य प्रोत्कम्पितप्रचुरतालुकमस्तकस्य लक्ष्मीनृसिंह मम देहि करावलम्बम् संसारकूपमतिघोरमगाधमूलं सम्प्राप्य दुःखसतसर्पसमाकुलस्य दीनस्य देवकृपया पदमागतस्य स्या लक्ष्मीनृसिंह मम देहि करावलम्बम् संसारभीकरकरीन्द्रकराभिगाता निष्पीड्यमानवपुषः सकलार्तिना सा प्राणप्रयाणभवभीतिसमाकुलस्या लक्ष्मीनृसिंह मम देहि करावलम्बम् संसारसर्पविषदिक्तमहोकृतीव्रा ंष्ट्राग्रकोटिपरिदष्टविनष्टमूर्तेः नागारिवाहनसुधाप्तिनिवाससौरे नृसिंह मम देहि करावलम्बं संसारवृक्षमघबीजमनन्तकर्मा सेखायुतं कर्णपत्रमनङ्गपुष्पम् आरुह्य दुःखफलितं पततो दयालो लक्ष्मीनृसिंह मम देहि करावलम्बं संसारसागरविशालकरालकाला नक्रग्रहग्रसितनिग्रहविग्रहस्य व्यग्रस्य रागनचयोर्मिनिपीडतस्या लक्ष्मीनृसिंह मम देहि करावलम्बं दीनं विलोकय विभो करुणानि धेमां प्रह्लादखेदपरिहारपरावतारा लक्ष्मीनृसिंह मम देहि करावलम्बम् संसारघोरगहनी चरतो मुरारी मारोग्रभीकरमृगप्रचुरार्ति तस्या आतस्यमश्चरनिधागसुदुःखितस्या लक्ष्मीनृसिंह मम देहि करावलम्बम् बलेयमभटा बहु तर्चयन्तः कर्षन्ति यत्र भवपासतैर्युतं माम् एकाकिनं परवसं चकितं दयालो लक्ष्मीनृसिंह मम देहि लक्ष्मीपते कमलनाभसुरे सविष्णो यज्ञेशयज्ञमधुसूदनविस्वरूपा ब्रह्मण्य केशव जनार्दन वासुदेवा लक्ष्मीनृसिंहमम देहि करावलम्बम् एकेन चक्रमपरेण करेण सिंहम् अन्येन सिन्धुतनयामवलम्ब्य तिष्ठन् वामीतरेण वरदाभयपद्मचिह्नम् लक्ष्मीनृसिंह मम देहि करावलम्बम् अन्धस्य मे हृतविवेकमहाधनस्य चोरैर्महाबलिभिरीन्द्रियनामधेयैः मोहान्धकारकुहरे विनिपातितस्य लक्ष्मीनृसिंह मम देहि करावलम्बम् प्रह्लादनारदपरासरपुण्डरीका व्यासाधिभागवत पुङ्गवहृन्निवासा भक्तानुरक्तपरिपालनपारिजाता लक्ष्मीनृसिंह मम देहि करावलम्बं लक्ष्मीनृसिंहचरणाब्जमधुव्रतेना स्तोत्रं कृतं शुभकरं भुवि शङ्करेण ये तत्पठन्ति मनुजा हरिभक्तियुक्ताः ते यान्ति तत्पदसरोचमखण्डरूपं लक्ष्मीनृसिंह मम देहि लक्ष्मीन मम देहि करावलम्बम् इति श्रीमद्गोविन्दभगवत्पादशिष्य श्रीमत् शङ्करभगवत्पादविरचितं श्रीलक्ष्मीनृसिंहकरुणारसस्तोत्रं सम्पूर्णम्